शिवानंद लहरी बै आदिशंकराचार्या बाणत्वं वृषभत्वमर्धमपुषा भार्यात्वमार्यापते ये घोणित्वं सखिता मृदंगवहता चेत्यादिरूपं दधो त्वत्पादे नयनार्पणं च कृतवान् त्वद्देह भागो हरिः पूज्यात् पूज्यतरस्स एव हि न चेत् को वा तदङ्गोऽधिकः बाणत्वं वृषभत्वमर्धवपुषां भार्यात्वमार्यापते ये घोणित्वं सखितां मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरस्स एव हि न चेत् को वा तदङ्गोऽधिकः बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरस्स एव हि न चेत्को वा तदन्योऽधिकः ओ आर्यापति ओ शिव विष्णु टुक् फॉर्म सच एज दट ऑफ बीइंग एन एरो being a bull, being a wife by taking half of your body, being a boar, being a female companion and being the bearer of the drum. He offered his eye at your feet. He is part of your body. Among those deserving honor, indeed he alone is most honorable. If not, who else is greater than him, my lord, is what Adi Shankaracharya is asking Lord Shiva. The message is here. Adi Shankara is telling about the greatness of Lord Vishnu, who is almost a part of Lord Shiva, who has offered everything of himself to Shiva. Om Namah Shivaya, Shri Gurubhyo Namaha.